शास्त्र सिद्धांत लेश संग्रहस्य प्रथम परिच्छेदे क्रियमाणम् इदं तृतीयं भाषणम्। अत्र विषयः श्रवण विधि विचारे अपूर्व नियम विधि पक्षौ इति। मंगलम्। श्रुति स्मृति पुराणानामालयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रित्वा प्रणमामि मुहुर्मुहुः। श्रवण विधि विचारे अपूर्व नियम विधि पक्षौ। श्रोतव्यः इत्यत्र अपूर्व विधिरस्ति इति पक्षमाश्रित्य प्रवृत्तं मतमस्ति प्रकटार्थकारस्य मतम्। श्रोतव्यः इत्यत्रैव नियम विधिरस्ति इति पक्षमाश्रित्य प्रवृत्तानि पंचमतानि। विवरणमतम्, विवरणैकदेशी मतम्, श्रवणं केवलं परोक्षज्ञानार्थकम् इति वादिनां मतम्, मनस्सहकारितया श्रवणम् अपरोक्षज्ञानार्थकम् इति वादिनां मतम्, किञ्च संक्षेप शारीरकानुसारिणां मतम्। आदौ अपूर्व विधि पक्षः। प्रकटार्थकारस्य मतम् इदम्। आदौ प्रकटार्थकारस्य परिचयः कः इति पश्यामः। अनुभूतिस्वरूपाचार्यः अस्ति प्रकटार्थकारः। अयम् आचार्यः त्रयोदशशतकीयः। शारीरकमीमांसा भाष्यस्य प्रकटार्थ विवरणं कृतवान् इति हेतोः अयम् आचार्यः प्रकटार्थकारः इति प्रसिद्धः। प्रायेण विवरणपथम् अनुसरन्नपि अयम् आचार्यः स्वस्य प्रकटार्थ विवरणे ग्रन्थे स्वकीयां काञ्चित् भाष्यव्याख्यान पद्धतिं तत्र तत्र रचयति। अस्य आचार्यस्य शिष्य आसीत् त्रयोदशशतकीयः आनन्दगिरिः। आनन्दगिरिः भाष्यव्याख्यान प्रसंगे प्रायेण विवरण प्रक्रियाम् आश्रयमाणोऽपि तत्त्वालोकः इति स्वतंत्र ग्रन्थे प्रकटार्थकारस्य पद्धतिम् अवलम्बते। अथ श्रवण विधि विषये प्रकटार्थकारस्य मतम् आलोचयामः। श्रवणे अपूर्व विधिः। कस्मात्? अप्राप्तस्य वाक्येन प्राप्तत्वात्। अत्र भवन्तः अपूर्व विधेः लक्षणं पूर्वोक्तं स्मरन्तु। श्रवणं ब्रह्म साक्षात्कार हेतुत्वेन अप्राप्तं वाक्य प्रमाणाद् अन्यत्र। श्रोतव्यः इति विधिवाक्यम् इति विधिवाक्यं विना अपरेण केनापि प्रमाणेन न ज्ञातुं शक्यते यत् वेदांत श्रवणं ब्रह्म साक्षात्कारस्य कारणमस्ति इति। कस्मात्? अन्वय व्यतिरेकौ न स्तः। वाक्य प्रमाणात् भिन्न प्रमाणेषु अन्वय व्यतिरेक रूपम् अनुमानं खलु मुख्यम्। अन्वय नियमोऽप्यत्र नास्ति, व्यतिरेक नियमोऽपि अत्र नास्ति। कथम्? यत्र वेदांत श्रवणं तत्र ब्रह्म साक्षात्कारः इति अन्वय नियमः। अयं नियमः व्यभिचरितः अस्ति। कुत्र? कृतश्रवणेषु बहुषु जनेषु। ये जनाः वेदांत श्रवणं कुर्वन्ति ते सर्वेपि नियमेन ब्रह्म साक्षात्कारं प्राप्नुवन्ति इति नास्ति। तस्मात् वेदान्तवाक्यानि श्रुत्वापि ब्रह्म ये न साक्षात्कुर्वन्ति तादृशेषु अयम् अन्वय नियमः व्यभिचरति। तस्मात् अन्वय नियमेन वेदांत श्रवणं ब्रह्म साक्षात्कार हेतुत्वेन अप्राप्तम्। तर्हि व्यतिरेक नियमं पश्यामः। यत्र वेदांत श्रवणाभावः तत्र ब्रह्म साक्षात्काराभावः इति व्यतिरेक नियमः। अत्रैकं स्मरणीयं न्यायमतानुसारं
यत्र ब्रह्म साक्षात्काराभावः तत्र वेदांत श्रवणाभावः इति भवेत्। अत्र तु एवमेव स्वीकर्तव्यं, नो चेत् अन्वयः न भवति। कारणं मृग्यम्। एवं व्यतिरेक नियमं स्वीकुर्वन्तु। यत्र वेदांत श्रवणाभावः तत्र ब्रह्म साक्षात्काराभावः इति। अयं व्यतिरेक नियमः अपि व्यभिचरति। कुत्र? वामदेवे। वामदेवाचार्यः श्रूयते गर्भस्थः एव सन् वेदांत श्रवणम् अकृत्वैव ब्रह्म साक्षात्कृतवान्। तर्हि यत्र वेदांत श्रवणाभावः, वामदेवे वेदांत श्रवणाभावः अस्ति, किन्तु ब्रह्म साक्षात्काराभावः नास्ति, सः ब्रह्म साक्षात्कृतवान्। तस्मात् व्यतिरेक नियमोऽपि नास्ति, येन वेदांत श्रवणं ब्रह्म साक्षात्कार हेतुः इति ज्ञातुं शक्येत। तस्मात् अन्वय नियमाभावात् व्यतिरेक नियमाभावाच्च वेदांत श्रवणस्य ब्रह्म साक्षात्कार हेतुत्वेन प्राप्तिः विधिवाक्यं विना अन्येन केनापि प्रमाणेन न भवति। तस्मात् अप्राप्तस्य ब्रह्म साक्षात्कार हेतुत्वेन वेदांत श्रवणस्य प्राप्तिः विधिवाक्येनैव भवति इत्यतः अयं विधिः अपूर्व विधिः भवति। उक्त सिद्धान्ते भाष्य प्रमाणमस्ति। भाष्यकाराणामेव व्याख्यान प्रस्थानानि अत्र परीक्ष्यन्ते। तस्मात् साक्षात् भाष्यवाक्यं शंकर भगवत्पादानाम् अत्र प्रमाणायते। अपूर्व विधि पक्षे भाष्य प्रमाणमिदम्। ग्रन्थः मया पठ्यते। सहकार्यन्तर विधिः पक्षेण तृतीयं तद्वतो विद्यादिवत् इत्यधिकरणे विद्या सहकारिणो मौनस्य बाल्य पाण्डित्यवत् विधिरेव आश्रयितव्यः अपूर्वत्वात् इति पाण्डित्य शब्द शब्दिते श्रवणे अपूर्व विधिरेव अंगीकृतः इति भाष्यकारैः इति वाक्यशेषः। भाष्यकाराणां वाक्यमस्ति इदम्। विद्या सहकारिणो मौनस्य बाल्य पाण्डित्यवत् विधिरेव आश्रयितव्यः अपूर्वत्वात्। सर्वं स्पष्टम्। अथ नियम विधि पक्षः। तत्र पंच मतानि सन्ति इत्युक्तम्। तत्र आदौ विवरणानुसारिणां मतम्। विवरणं नाम किम्? विवरणमिति वेदांत संप्रदाये प्रसिद्धः कश्चन ग्रन्थः उच्यते। श्री पद्मपादाचार्याणां पंचपादिकायाः श्री प्रकाशात्मयतिकृतं व्याख्यानं विवरणम् इति प्रसिद्धम्। विवरणाख्य व्याख्यानेन भाष्य व्याख्यानस्य बहुअनुमोदितां नवीनां काञ्चित् सरणिं प्राणैषीत् प्रकाशात्मयतिः। विवरणमाश्रित्य वेदांत संप्रदाये प्रसिद्धमेकं भाष्य व्याख्यान प्रस्थानं प्रवृत्तम्। इदं प्रस्थानम् आश्रित्य प्रवर्तमानाः आचार्याः श्रवणे नियम विधिम् इच्छन्ति, अपूर्व विधिं प्रत्याख्यान्ति। तथा हि श्रवणे अपूर्व विधेः अभावः कस्मात्? विवरणानुसारिणः वदन्ति प्रमाणान्तरेण प्राप्तत्वात्। ब्रह्म साक्षात्कार कारणत्वेन वेदांत श्रवणं प्रमाणान्तरेण श्रोतव्यः इति वाक्यात् इत्यादि वाक्यात् अन्येन प्रमाणेन प्राप्तमेव। वेदांत श्रवणं ब्रह्म साक्षात्कार हेतुः इत्यत्र अन्वय व्यतिरेक प्रमाणमस्ति। यत्र वेदांत श्रवणं तत्र ब्रह्म साक्षात्कारः इत्याद्यौ अन्वय व्यतिरेक नियमौ व्यभिचरतः इति प्रकटार्थकारः अवोचत्। नेति विवरणानुसारिणः प्रदर्शिते अन्वय नियमस्य व्यभिचारस्थले, व्यभिचारस्थलं किमासीत्? कृतश्रवणाः अपि जनाः केचन ब्रह्म साक्षात्कारं न प्राप्नुवन्ति। तस्मात् ते जनाः
अन्वय नियमस्य व्यभिचारस्थलभूताः। तत्र सहकारी कारणानां वैकल्यं कारणं भवितुमर्हति। पुष्कल कारण सत्वे हि कार्यमुत्पद्यते। वेदांत श्रवणं कृतवन्तश्चेदपि तत्र सहकारी कारणं किमपि विकलं स्यात्। तस्मात् कारणं पुष्कलं नास्ति इत्यतः ब्रह्म साक्षात्कारः न जातः इति व्याख्येयम्। तस्मात् अन्वय नियमस्य व्यभिचारस्थलं तत् इति न वक्तव्यम्। किंच प्रदर्शिते व्यतिरेक नियमस्य व्यभिचारस्थले तत्स्थलमासीत् वामदेवादयः। तत्र पूर्वजन्मनि वेदांत श्रवणं कृतमासीत् वामदेवादिभिः इति ग्राह्यम्, अतो न व्यभिचारः। तस्मात् किम् अपूर्व विधेः स्वीकारः अयुक्तः, श्रवणे नियम विधिरेव युक्तः। अत्र भाष्य प्रमाणं किम्? श्रवणे नियम विधिः अस्ति इत्यत्र विवरणानुसारिणः भाष्य प्रमाणमाहुः। यथा ग्रन्थं पठामि। आवृत्तिरसकृत् उपदेशात् इत्यधिकरण भाष्ये दर्शन पर्यवसानानि हि श्रवणादीनि आवर्त्यमानानि दृष्टार्थानि भवन्ति यथा अवघातादीनि तण्डुल निष्पत्ति पर्यवसानानि इति श्रवणस्य ब्रह्मदर्शनार्थस्य दृष्टार्थतया दार्शपूर्णमासिक अवघात न्याय प्राप्तौ आवृत्त्युपदेशः इति। अधस्ताद् रेखया साक्षात् भाष्यांशः प्रदर्शितः। अनेन भाष्यांशेन ज्ञायते यत् भाष्यकाराणामपि श्रवणे नियम विधि पक्ष एव इष्टः इति। अस्य भाष्यवाक्यस्य अपूर्व विधि पक्षे असांगत्यं, नियम विधि पक्षे च सांगत्यम् इति विवरणानुसारिणः मन्यन्ते। तत्कथम्? उक्त भाष्यवाक्यस्य अपूर्व विधि पक्षः अंगीक्रियते चेत् असंगतिः भवति। यतोहि यत्र आवृत्त्युपदेशः तत्र दृष्ट प्रयोजनवत्वं भवेत्, दार्शपूर्णमासावघातवत्। तथा हि व्रीहीन् अवहन्ति इति दर्शपूर्णमासयागे अवघातः विहितः अस्ति। अत्र तण्डुल निष्पत्तिः भवति दृष्टं प्रयोजनम्। तण्डुल निष्पत्तिः दृष्टं प्रयोजनं खलु। व्रीहीणाम् अवहननं क्रियते चेत् तण्डुल निष्पादनम् अन्ततः दृश्येत। ज्योतिष्टोमवत् अदृष्टं प्रयोजनमुद्दिश्य न क्रियते इति। ज्योतिष्टोम स्थले ज्योतिष्टोम यागं पूरयित्वा अदृष्टमेव प्राप्नुवन्ति यागकर्तारः। स्वर्गादिकं परमुत्पद्यते, चक्षुषोः पुरस्तात् झटिति नोत्पद्यते। किन्तु तथा नास्ति व्रीहीणाम् अवहनन स्थले। तण्डुल निष्पत्तिः साक्षात् प्रयोजनं प्राप्तुं शक्यते। यावत् तत् प्रयोजनं नोपलभ्यते तावत् अवहननस्य आवृत्तिः अवगम्यते। एकवारम् आवृत्तिः क्रियते चेत् तण्डुल निष्पत्तिः न भवति। दृष्टप्रयोजनवत्वात् व्रीहीणाम् अवहननस्य आवृत्तिः कर्तव्या भवति यावन्न प्रयोजनं दृश्यते। एवञ्च दृष्टप्रयोजनवत्वात् दर्शपूर्णमास सम्बद्धे अवघाते आवृत्तिः अंगीक्रियते। व्रीहीन् अवहन्ति इत्यत्र अवहननस्य आवृत्तिरिष्टा। कस्मात्? अत्र दृष्टं प्रयोजनम् अस्ति इत्यतः। तस्मात् यथोक्तं यत्र आवृत्त्युपदेशः तत्र दृष्टप्रयोजनं स्यात्, अथवा दृष्टप्रयोजनम् अस्ति चेत् आवृत्तिः अंगीकर्तव्या दार्शपूर्णमास अवघातवत्। द्वितीयं दृष्टप्रयोजनवत्व अभावे आवृत्त्युपदेशस्य अभावः सर्वौषधावघातवत्। तथा च सर्वौषधस्य पूरयित्वा अवहन्ति अथैतद् उपदधाति इति
अग्निचयन यागे अवघातो विहितः अस्ति। अत्र विहितः यः अवघातः सः आवर्तनीयस्तु नास्ति। तस्मात् अत्र सर्वौषधस्य पूरणं कृत्वा अवहननं यद् विहितं तस्य दृष्टं प्रयोजनं किमपि नास्ति। अत्र विहितः औषधावघातः उलूखलस्य संस्काराय क्रियते। उलूखल संस्कारः अदृष्टं फलम्, अतएव सकृद अवघातेन कार्यं सेत्स्यति, नावृत्तिः कर्तव्या। एवञ्च दृष्टप्रयोजन अभावात् अग्निचयन संबद्धे सर्वौषधावघाते आवृत्तिः नाङ्गीक्रियते। दृष्टप्रयोजनवत्व अभावे आवृत्त्युपदेशाभावः सर्वौषधावघातवत्। एवञ्च इदं सिद्धं यत्र आवृत्त्युपदेशः तत्र दार्शपूर्णमासिका अवघात न्याय प्राप्तिः। यत्र आवृत्त्युपदेशो नास्ति अपितु संस्कारार्थत्वमेवास्ति, अदृष्टं प्रयोजनमेवास्ति, तत्र सर्वौषधावघात न्याय प्रसक्तिः। दार्शपूर्णमासिका अवघात विधिः नियम विधिरस्ति स्मरणीयम्। सर्वौषधावघात विधिश्च अपूर्व विधिः भवति। प्रकृत भाष्ये भगवत्पादानां यः भाष्यांशः आवृत्तिरसकृदुपदेशाद् इत्यधिकरण स्थले अस्ति, यश्चात्र विवरणानुसारिभिः उद्धृतः, तत्र श्रवणादीनाम् आवृत्तिरुपदिष्टा ब्रह्मदर्शन पर्यवसानत्वेन श्रवणादीनां दृष्टार्थत्वञ्च अवगम्यते अत्र। अतः श्रवणादिस्थले दार्शपूर्णमासिकावघातन्याय प्राप्तिः भवति, न तु सर्वौषधावघातन्याय प्रसक्तिः। दार्शपूर्णमासिकावघातन्याय प्राप्तौ दार्शपूर्णमासिकावघात विधिः नियम विधिरस्ति इत्यतः श्रवणेपि नियम विधिरेव अंगीकर्तव्यः भवति, न तु अपूर्व विधिः इति सिद्धम्। एवं श्रवणादौ नियम विधिरेवेति सिद्धम्। नियम विधेः लक्षणं च स्मर्तव्यम्। पक्षप्राप्तस्य अप्राप्तांश परिपूर्ण फलको विधिः नियमः इति। वेदांत श्रवणे नियम विध्यभावे वेदांत श्रवणस्य पाक्षिकत्वं वक्तव्यम्। अन्यथा वेदांत श्रवणे नियम विधिरिति पक्षः न समञ्जसः स्यात्। वेदांत श्रवणेन सह ब्रह्म साक्षात्कार हेतुत्वेन साधनान्तरमपि प्राप्तं भवति चेदेव वेदांत श्रवणं पाक्षिकं भविष्यति। एवं वेदांत श्रवणस्य पाक्षिकत्वम् अस्ति चेदेव नियम विधेः किमपि फलं भविष्यति। अतः यः नियम विधिं वेदांत श्रवणे अंगीकरोति सः इदं स्पष्टीकुर्यात्। किं वेदांत श्रवणेन सह किम अन्यत् साधनान्तरं ब्रह्म साक्षात्कार हेतुत्वेन प्राप्तं, येन वेदांत श्रवणं पाक्षिकं संजातं, येन च नियम विधिः अंगीकर्तव्यः भवति इति। विवरणानुसारिणः वेदांत श्रवणस्य पाक्षिकत्वं कथं भवति इत्यत्र पंच पक्षान् अंगीकरोति। तान् पक्षान् क्रमशः वदामि। तत्र प्रथमः पक्षः उच्यते। येनेन्द्रियेण यस्य विषयस्य सामान्यतो ग्रहणं भवति तस्य विषयस्य विशेषतो ग्रहणाय तस्यैव इन्द्रियस्य मनसा सामान्यतः तस्यैव इन्द्रियस्य प्रणिधानं कार्यम् इति लोकाद् गम्यते। यथा रूपदर्शन स्थले चक्षुरिन्द्रियेण खलु रूपस्य सामान्यतो दर्शनम्, रूपस्य विशेषतो दर्शनमपि तेनैव इन्द्रियेण। सप्रणिधानं चक्षुः प्रवर्त्यते चेत् तच्चक्षु
रूपस्य विशेषमपि गृह्णाति। एवं लोकाद् किमवगम्यते? अंतरिन्द्रियेण मनसा आत्मा सामान्यतः गृहीतः अस्ति इत्यतः आत्मनः विशेषतो ग्रहणाय अपि तस्य मनसः एव सप्रणिधानं प्रवृत्तिः कर्तव्या इति गम्येत। तदुच्यते अंतरिन्द्रियेण मनसा सामान्यतः आत्मनि गृहीते अहमहमिति आत्मनः विशेषतो ग्रहणाय ब्रह्मस्वरूपतया ग्रहणाय अपि तस्यैव मनसः प्रणिधानं कर्तव्यम् इति चिन्त्येत। एवञ्च किं जातम्? आत्मस्वरूप साक्षात्काराय ब्रह्मविद्यायै वेदान्तश्रवणमपि प्राप्तम् उपायत्वेन, मनसः प्रणिधानमपि प्राप्तम्। एवं सति ब्रह्म साक्षात्काराय साधनद्वयस्य सिद्धौ वेदांत श्रवणे प्रवृत्ति पाक्षिकी। कस्मात्? साधनान्तरेण अपि मनसः प्रणिधानेन अपि ब्रह्मविद्या प्राप्येत इति चिन्त्यते। एवं प्रकारेण वेदांत श्रवणस्य पक्षतः प्राप्तौ सा माभूत्। वेदांत श्रवणस्य प्राप्तिः पक्षतः माभूत्, अपितु ब्रह्मविद्यायै वेदांत श्रवण रूपस्य उपायस्य एव उपयोगः अस्तु इति धिया तस्य परिपूरणाय वेदांत श्रवणे नियमविधिः। एवञ्च वेदांत श्रवणस्य पाक्षिकत्वं कथम् इत्यत्र प्रथमपक्षः अयम्, अस्यैव संग्रहः। अंतरिन्द्रियस्य मनसः प्रणिधानेन अपि ब्रह्मावगतिः संभवति इति पक्षे तदर्थं ब्रह्मावगत्यर्थं वेदांत श्रवणस्य पाक्षिकत्वम्। अतः ब्रह्मावगत्यै वेदांत श्रवणे एव प्रवृत्तिः कर्तव्या मुमुक्षुणा इति धिया वेदांत श्रवणे श्रोतव्यः इति नियमविधिः। अथ वेदांत श्रवणस्य पाक्षिकत्वं कथमागतम् इत्यत्र द्वितीयः पक्षः। भिन्नात्म विचार रूपे शास्त्रांतर श्रवणेपि पक्षे प्रवृत्तिः स्याद् इति अद्वैतात्मपर वेदांत श्रवण नियम विधिरयम् इति। अस्येदं तात्पर्यम्। भिन्नात्म विचार रूपं शास्त्रांतर श्रवणम् इत्यस्य द्वैत विशिष्टाद्वैतादि वेदांत शास्त्र श्रवणम् वर्तते। अयमर्थः। अद्वैतात्मपर वेदांत श्रवणम् इत्यस्य शांकर वेदांत श्रवणम् इत्यर्थः। एवञ्च ब्रह्मविद्यायै द्वैतादि वेदांत शास्त्र श्रवणमपि कर्तुं शक्यते, अद्वैतात्मपर वेदांत श्रवणमपि कर्तुं शक्यते इति भिन्न साधनानां प्राप्तौ अद्वैतात्मपर वेदांत श्रवणे पाक्षिकत्वं जातम्। तन्माभूत् इति अद्वैतात्मपर वेदांत श्रवणे नियमविधिः श्रोतव्यः इत्यस्य अयमर्थः उच्यते। अथ तृतीयः पक्षः। लिखित पाठादिना अपि स्वाध्याय ग्रहण प्रसक्तौ स्वप्रयत्न मात्र पूर्वकस्यापि वेदांत विचारस्य सत्ता निश्चय रूप ब्रह्म साक्षात्कारार्थत्वेन पक्षे प्राप्तौ गुरुमुखाधीन वेदांत नियम विधिः इति। अस्य तात्पर्यम् सत्तानिश्चय रूपं ब्रह्मज्ञानमपि अस्ति। ब्रह्मज्ञानं सत्तानिश्चय रूपमपि भवति, अपरोक्ष रूपमपि भवति, परोक्ष रूपमपि भवति। येन केनचित् प्रकारेण ब्रह्म साक्षात्कारार्थं लिखित पाठादिना अपि वेदांत विचारः उपायः भवति। किन्तु गुरुमुखाधीन वेदांत श्रवणम् एव श्रुत्या वास्तविक ब्रह्म साक्षात्काराय इष्यते। एवञ्च ब्रह्म साक्षात्काराय लिखित पाठ पुरस्सरं वेदांत श्रवणम् उपायः, अपि च गुरुमुखाधीनं वेदांत श्रवणम् अपि उपायः। एवं गुरुमुखाधीन वेदांत श्रवणस्य पाक्षिकत्वम्।
तन्माभूत् पाक्षिकत्वं माभूत् किन्तु गुरुमुखाधीन श्रवणमपि गुरुमुखाधीन श्रवणम् एव कर्तव्यम् इति धिया तत्र गुरुमुखाधीन वेदांत श्रवणे श्रोतव्यः इति नियमविधिः। अथ चतुर्थ पक्षः अद्वैतात्मपर भाषा प्रबंध श्रवणस्य पक्षे प्राप्तौ वेदांत श्रवणे नियमविधिः इति। अयमर्थः अद्वैतात्मपरकतया तमिल इंग्लिश इत्यादि भाषाभिरपि प्रबन्धाः कृताः सन्ति। संस्कृत भाषया अपि वेदांत शास्त्रं निबद्धं शाङ्करम्। एवं स्थितौ वेदांत श्रवणं भाषा प्रबन्धैरपि कर्तुं शक्यते, संस्कृत भाषया निबद्ध शास्त्रेणापि कर्तुं शक्यते। एवं संस्कृत भाषया वेदांत श्रवणे पाक्षिकत्वम् आगतं तन्माभूत् इति वेदांत श्रवणे संस्कृत भाषा निबद्ध वेदांत श्रवणे नियमविधिः। अथ पंचमः पक्षः यथा मंत्रैरेव मंत्रार्थ स्मृतिः साध्या इति नियमः तन्मूलक कल्पसूत्र आत्मीय ग्रहणक वाक्यादीनाम् अपि पक्षे प्राप्तेः तथा वेदांत मूलकेतिहास पुराण पौरुषेय प्रबन्धानाम् अपि पक्षे प्राप्ति संभवात् नियमोऽयम् अस्तु। तात्पर्यमिदं मंत्रैरेव मंत्रार्थ स्मृति साध्या इति पूर्वमीमांसायां नियमविधिः श्रूयते। यज्ञादि कर्मस्थले कस्मात् परं किं कर्तव्यम् अनुष्ठानम् इति स्मर्तुम् इति स्मरणार्थं सौकर्याय ऋत्विजः कल्पसूत्रादिकं स्मरन्ति अथवा आत्मीय ग्रहणक वाक्यानि स्मरन्ति। आत्मीय ग्रहणक वाक्यानि इत्युक्ते स्वयमेव निर्मितं किमपि वाक्यजातम्, किन्तु शास्त्रेण नियम्यते एवं न कर्तव्यम्। पौरुषेय वाक्यैः कस्मात् परं किमिति अनुष्ठानजातं न स्मर्तव्यम्। तदर्थं मन्त्राः एव उपायभूताः कर्तव्याः। मंत्रैरेव मंत्रार्थ स्मृति साध्या, मंत्रस्मरण पुरस्सरं कस्मात् परं किमिति स्मर्तव्यं। तत्र पौरुषेय वाक्यानां स्वकृत वाक्यानां वा प्रयोगः न कर्तव्यः। एवं नियमः क्रियते। तद्वदेव अत्रापि प्रसंगे वेदांत मूलकेतिहास पुराण पौरुषेय प्रबन्धानामपि पक्षे प्राप्ति संभवात्। वेदांत मूलक इतिहास पुराणादि शास्त्रं पौरुषेयं वर्तते, तस्य श्रवणेनापि वेदांत श्रवणं संपादयामि इति न चिन्तनीयम्, अपितु औपनिषदम् अपौरुषेयं शास्त्रमेव श्रोतव्यम् इति औपनिषद अपौरुषेय शास्त्रे नियमनं क्रियते, श्रोतव्यः इति। एवं वेदांत श्रवणस्य पाक्षिकत्वं कथं येन नियमविधिः श्रोतव्यः इति क्रियते इत्यत्र पञ्चपक्षाः उपन्यस्ताः। एवं विवरणानुसारिणां मतं नियमविधिपक्षे समाप्तम्। अथ विवरणैकदेशिनां मतं। विवरणैकदेशिनामपि मतं नियमविधिरेव इत्येव। श्रवणे नियमविधिमेव विवरणैकदेशिनोऽपि इमे अङ्गीकुर्वन्ति। किन्तु कथम् एकदेशित्वमेतेषां? शाब्द अपरोक्षवादस्य यथायथम् अस्वीकाराद् एतेषाम् एकदेशित्वं सञ्जातम्। तदुच्यते विवरणानुसारिणां मुख्यः सिद्धान्तः अस्ति शब्दतः वेदांत शब्दादेव ब्रह्मणः अपरोक्षज्ञानं जायते इति। सोऽयं वादः शाब्द अपरोक्षवादः इति प्रसिद्धः। अस्य अंशतः ग्रहणम् इमे एकदेशिनः कुर्वन्ति। तदुच्यते शाब्द अपरोक्षवादानुसारं वेदांत रूपस्य शब्द प्रमाणस्य श्रवणेनैव तस्य श्रवणमात्रेण ब्रह्म विषयकम् अपरोक्ष ज्ञानम् उत्पद्यते। प्रकृतैकदेशिनां वादिनां मते तु मनन निदिध्यासन सहकृतात् वेदांत शब्दात् अपरोक्ष ज्ञानोत्पत्तिः भवति, न तु श्रुतात्। इत्युक्ते
श्रुताद् वेदांत शब्दात् अपरोक्ष ज्ञानं न भवति, अपितु परोक्ष ज्ञानमेव भवति। वेदांत श्रवणात् परोक्ष ज्ञानं, वेदांत शब्दानां वेदांत शब्द प्रमाणस्य मनन निदिध्यासनाभ्यां तु अपरोक्ष ज्ञानम् इति एतेषाम् एकदेशिनां मतं स्थितम्। इमे एकदेशिनः तथा च आहुः कृतश्रवणस्य मुमुक्षोः प्रथमं शब्दात् निर्विचिकित्सं शब्देन वेदांत शास्त्रमुच्यते। वेदांत वाक्यात् निर्विचिकित्सं परोक्ष ज्ञानमेव उत्पद्यते। शब्दस्य परोक्ष ज्ञान जनन स्वाभाव्येन क्लिप्त सामर्थ्य अनतिलंघनात् इति। वेदांत शास्त्रं शब्द प्रमाणमस्ति। शब्दस्य परोक्ष ज्ञान जनने एव सामर्थ्यमस्ति। सः तस्य स्वभावः, तस्य उल्लंघनं कल्पयितुं न शक्यते। तस्मात् वेदांत शास्त्रात् श्रुतात् वेदांत शब्द श्रवणात् ब्रह्मण परोक्ष ज्ञानमेव आदौ भवति। पश्चात् कृत मनन निदिध्यासनस्य मुमुक्षोः तस्यैव शब्दस्य मननेन निदिध्यासनेन च सहकारी विशेष संपन्नात् तत एव शब्दाद् इत्यर्थः। वेदांत शास्त्रात् पुनः अपरोक्ष ज्ञानमपि जायते कालेन। एवञ्च वेदान्तानां श्रवणम् अपरोक्ष ब्रह्म साक्षात्कारमुद्दिश्य न भवितुमर्हति। कस्मात् वेदांत श्रवणस्य ब्रह्मणः अपरोक्ष ज्ञानं न फलम्, परोक्ष ज्ञानमेव फलम्। तस्मात् वेदांत श्रवणं परोक्ष साक्षात्कारमुद्दिश्यैव कर्तुं शक्यते। तस्मात् किमागतम् परोक्ष शाब्द ज्ञानोद्देशेन ब्रह्मणः वेदांत शास्त्रात् परोक्ष ज्ञानमुद्दिश्य श्रवणे नियम विधिः। पूर्वमते किं विवरणमते अपरोक्ष ज्ञानोद्देशेन एव वेदांत श्रवणे विधिः, नियम विधिः। अयं भेदः अत्र लक्षणीयः। तदुद्देशेन श्रवणस्य पक्षप्राप्तिस्तु पूर्ववदेव पञ्चधा वक्तव्या। पूर्वं वेदांत श्रवणस्य पाक्षिकत्वं कथम् इत्यस्य समाधान रूपाः पञ्चपक्षाः उपन्यस्ताः। तद्वदेव अत्रापि पञ्चपक्षाः समानरीत्या वक्तव्याः। केवलं भेदः अयमेव यत् श्रवणे नियमविधिरेव अस्ति। श्रवणस्य पाक्षिकत्वमपि यथा पूर्वं तथा पञ्चथा भवति। श्रवणं किमर्थं क्रियते, किमुद्दिश्य क्रियते इत्यत्र भेदः। विवरणमते श्रवणं ब्रह्मणः अपरोक्ष ज्ञानमुद्दिश्य, अत्र ब्रह्मणः परोक्ष ज्ञानमुद्दिश्य। अथ नियमविधिपक्षे तृतीयं मतम् श्रवणं केवलं परोक्ष ज्ञानार्थकम् इति वादिनां मतम् इदम्। इमे वादिनः अपि श्रोतव्यः इत्यत्र नियमविधिरेव अस्ति इति वदन्ति। किन्तु भेदः कुत्र? विवरणमते ब्रह्मणः अपरोक्ष साक्षात्कारमुद्दिश्य श्रवणे नियमविधिः। विवरणैकदेशिनां पूर्वेषां मते ब्रह्मणः परोक्ष ज्ञानमुद्दिश्य श्रवणे विधिः। किन्तु अनन्तरं तत एव शब्दात् मनन निदिध्यासन सहितात् अपरोक्ष ज्ञानमपि उत्पद्यते इत्यप्युक्तम्। तस्मात् वेदांत वाक्यं श्रुतं चेत् परोक्ष ज्ञानं, मनन निदिध्यासन सहकृतं चेत् अपरोक्ष ज्ञानं, तत्र फलम्। अत्र किं श्रवणं केवलं परोक्ष ज्ञानार्थकम् इति मतमस्ति। पूर्वप्रदर्शितेभ्यो विवरणैकदेशिभ्यः अयं भेदः। एतेषां पूर्वोक्ताः विवरणैकदेशिनः वेदान्तवाक्यरूप शब्दप्रमाणस्य श्रवणमात्रेण अपरोक्ष ज्ञानस्य असम्भवं वदन्तोपि मनन निदिध्यासनाभ्यां सहकृतस्य शब्दस्य अपरोक्ष ज्ञानोत्पत्ति साधनत्वम् आहुः। प्रकृतपक्षीयास्तु इमे
शब्दः केवलं परोक्षज्ञानार्थमेव उपकरोति, स शब्दः श्रवणसहकृतो वास्तु मनननिदिध्यासनसहकृतो वास्तु इति वदन्ति। तर्हि अपरोक्षज्ञानं कथं भवति? तत् संस्कृतेन मनसा भवति। मनसैव अपरोक्षज्ञानं, संस्कृतेन मनसा अपरोक्षज्ञानम् इति एतेषां प्रकृतवादिनाम् अभिप्रायः। एवञ्च एतेषां मते परोक्षज्ञानार्थं केवलं परोक्षज्ञानार्थं वेदान्तश्रवणे नियमविधिः, परोक्षज्ञाने सिद्धे ततः अपरोक्षज्ञानं तु संस्कृतेन मनसा भवति। अथ नियमविधिपक्षे चतुर्थं मतम्, मनस्सहकारितया श्रवणम् अपरोक्षज्ञानार्थकम् इति वादिनां मतम्। इमेपि नियमविधिपक्षमेव अङ्गीकुर्वन्ति, किन्तु श्रवणं किमर्थं कर्तव्यम् इत्यत्र विवादः एतेषाम् अस्ति। पूर्वप्रदर्शितेभ्यः श्रवणं केवलं परोक्षज्ञानार्थकम् इति वदद्भ्यः वादिभ्यः प्रकृतवादिनां भेदोऽयम्। पूर्वोक्ताः वेदान्तश्रवणम् इत्युक्ते श्रुतं वेदान्तरूपं शब्दप्रमाणं परोक्षज्ञानमेव केवलं जनयति इति वदन्ति। मनः एव केवलम् अपरोक्षज्ञानकरणम् इत्यपि आहुः। इमे प्रकृताः वादिनः तु श्रवणं मनस्सहकारितया अपरोक्षज्ञानजनकम् इति स्वीकुर्वन्ति। मनसा अपरोक्षज्ञानं भवति चेदपि अस्मिन् अंशे पूर्ववादिभिः सह सामञ्जस्यम् एतेषां, किन्तु मनसा भवति चेदपि मनसः सहकारिरूपेण वेदान्तश्रवणमस्ति इति वदन्ति। पूर्वोक्ताः परोक्षज्ञानार्थत्वेनैव श्रवणे नियमविधिम् अवदन्। केवलं परोक्षज्ञानार्थत्वेनैव श्रवणे नियमविधिः इत्याहुः। यस्माद्धि वेदान्तश्रवणस्य परोक्षज्ञानमेव केवलं फलं तेषां मते। किन्तु इमे मनस्सहकारितया अपरोक्षज्ञानोत्पादनार्थत्वेनैव श्रवणे नियमविधिः इति उररीकुर्वन्ति। कस्मात्? मनस्सहकारिरूपेण श्रवणम् उपयुज्यते अपरोक्षज्ञानार्थम्, तस्मात् श्रोतव्यः इत्यत्र मनस्सहकारितया अपरोक्षज्ञानार्थत्वेन वेदान्तश्रवणं कर्तव्यम् इति नियमनं क्रियते श्रुत्या इति प्रकृतवादिनां मतं स्थितम्। अथ नियमविधिपक्षे पंचमं मतं संक्षेपशारीरकानुसारिणाम्। संक्षेपशारीरकं नाम किम्? ग्रन्थस्य नाम अस्ति इदं। श्री सर्वज्ञात्ममुनिना नवमशतकीयेन आचार्येण संक्षेपशारीरकं कृतं। पद्यात्मिका कृतिरस्ति। श्री सुरेश्वर भगवत्पादानां वेदांत बोधन सरणिमाश्रित्य प्रायेण ग्रन्थे वेदांत विचारः कृतः अस्ति। अतएव संक्षेपशारीरकं केचन विद्वांसः वार्तिकप्रस्थाने अंतर्भावयन्ति। वस्तुतस्तु संक्षेपशारीरककाराः बहुत्र स्वीयं नवीनं प्रस्थानम् आरचयन्ति। संक्षेपशारीरककारस्य अत्र स्मरणीयमेकं मतम् इदं, प्रसंगे स्मरणीयमिदं, वेदान्तवाक्यरूप शब्दः एव ब्रह्मज्ञानस्य कारणं च। वेदान्तवाक्यं, वेदान्तशास्त्रं, वेदान्तोपदेशः स एव करणं ब्रह्मज्ञानं प्रति, अपरोक्ष ब्रह्म विद्यां प्रति, न तु तज्ज्ञानानुकूलं वेदान्तवाक्यरूप शब्दस्य तात्पर्य विचारात्मकं श्रवणम् इति। अस्य आचार्यस्य मते श्रवणं तात्पर्य विचारात्मकमस्ति। वेदांत वाक्य रूपस्य शब्दस्य अर्थे प्राप्तव्ये तस्य तात्पर्यं बोद्धव्यं, तात्पर्य निर्णयः भवेत्। आकांक्षा, योग्यता, आसक्तिः, तात्पर्य ज्ञानम् इत्यादिकं सहकारिरूपेण उपकरोति वाक्यार्थस्थले, न्यायमतेपि तथा।
वेदान्तवाक्यरूपशब्दस्य अर्थज्ञाने तात्पर्यनिर्णयः उपकरोति। तात्पर्यनिर्णयार्थं विचारः कर्तव्यः, स विचार एव श्रवणम् इति संक्षेपशारीरकारस्य आचार्यस्य मतम्। अत्र इदं स्मरणीयं, नव्यन्यायोदयात् प्राक् प्राचीनन्यायमाश्रितेषु प्रमाणविचारस्थले करणं व्यापारः इत्यादि विषयेषु मतवैचित्र्यं बहुधा अविद्यत। एतद्विषये फणिभूषणतर्कवागीशस्य न्यायपरिचयः इति वङ्गीयग्रन्थः द्रष्टव्यः। यद्वास्तु अत्र इदं स्मरणीयम्, अस्य आचार्यस्य मते वेदान्तवाक्यमेव ब्रह्मज्ञानस्य करणं, न तु श्रवणं। श्रवणं तात्पर्यविचारात्मकं, तद् केवलम् उपकरोति तात्पर्यनिर्णयाय। इदम् अग्रे विशदीक्रियते। संक्षेपशारीरकानुसारिणां मते ब्रह्मज्ञानं प्रति वेदान्तवाक्यरूपः शब्दः एव प्रमाणं, करणम्। तात्पर्यनिश्चयस्यापि शाब्दज्ञानोत्पत्तौ कारणत्वम् अङ्गीक्रियते। तस्मात् वेदान्तवाक्यतात्पर्यनिर्णयानुकूलः न्यायविचारः भवति श्रवणं, तच्छ्रवणमपि उपक्रियते अस्मिन्, उपकरोति अत्र प्रसङ्गे। ईदृशे ऊहापोहात्मकमानसक्रियारूपविचारे श्रवणे विधिः भवति श्रोतव्यः इति। ननु वेदान्तवाक्यतात्पर्यनिर्णयानुकूलो न्यायविचारः श्रवणं मास्तु, अपितु तादृशविचारसिद्ध वेदान्तवाक्यतात्पर्यनिर्णयेन विशिष्टं वैदान्तिकं शाब्दज्ञानम् एव श्रवणमस्तु इति चेत् न। तात्पर्यमिदम्, अत्र पूर्वपक्षः वेदान्तवाक्यतात्पर्यनिर्णयाय अनुकूलः न्यायविचारः खलु श्रवणमिति संक्षेपशारीरकानुसारिणः वदन्ति। तन्मास्तु, तादृश विचारसिद्ध वेदान्तवाक्यतात्पर्यनिर्णयः एव तात्पर्यनिर्णयेन विशिष्टं वैदान्तिकं शाब्दज्ञानमेव श्रवणमस्तु। इत्युक्ते विचाररूपं मास्तु श्रवणं, शाब्दज्ञानमेव श्रवणमस्तु इति। तदा उच्यते तथा न स्वीकर्तुं शक्यते, तथा सति तथा स्वीकृते श्रवणे विध्यसम्भवः, कस्मात् ज्ञाने विधिः न भवति। शाब्द्यां प्रमायां विधिः न भवति ज्ञाने विध्यनुपपत्तेः। कुत्रापि वेदान्तशास्त्रे निर्णयरूपे ज्ञाने, निश्चयरूपे ज्ञाने विधिः न भवति। तदर्थं यत् क्रियते मानसव्यापारो वा यः कश्चन भवति, तत्र व्यापारे भवितुमर्हति। तद् व्यापारात् निर्णयात्मकं ज्ञानं यत् फलरूपेण उत्पत्स्यते, तत्र विधिः नानुमन्यते केनापि वेदान्तिना। यद्यपि ज्ञाने विधिः नास्ति, तस्मात् ज्ञाने विध्यसम्भवात् श्रवणं शाब्दज्ञानरूपम् इति नाङ्गीक्रियते, अपितु विचाररूपम्। वेदांत शब्दज्ञानार्थम् उपकारकः यः तात्पर्यनिर्णयः, तदनुकूलः न्यायविचार एव श्रवणम्। तत्र तु विधिः सम्भवति। यद्यपि ज्ञाने विधिर्नास्ति, तात्पर्यनिर्णयानुकूलविचारे तु विधिः सम्भवति मानसक्रियारूपत्वात्। तस्मात् श्रवणे विधिम् अङ्गीकुर्वाणैः श्रवणं नाम वेदान्तवाक्यतात्पर्यनिर्णयाय क्रियमाणः न्यायविचारः इति स्वीकार्यं भवति इति संक्षेपशारीरकानुसारिणां मतम्। तस्मात् वयं श्रवणे विधिम् अङ्गीकुर्मः। श्रवणे विधिम् अङ्गीकुर्मश्चेत् श्रवणं शाब्दज्ञानात्मकं न भवितुमर्हति, अपितु तदर्थं क्रियमाणः न्यायविचारः इति तु विचाररूपम् इति तु भवितुमर्हति। तस्मात् वयं श्रवणं वेदान्तवाक्यनिर्णयाय क्रियमाणं न्यायविचाररूपं मानसं कर्म इति स्वीकुर्मः। तत्र श्रवणे श्रोतव्यः इति नियमविधिः इति एतेषां पक्षः। संग्रहं कुर्मः। विवरणमते
अपरोक्ष ज्ञानं फलं ज्ञात्वा वेदान्तानां श्रवणं कर्तव्यम्। ब्रह्मणः अपरोक्ष साक्षात्कार एव श्रवणस्य फलम् इति ज्ञात्वा तदर्थं श्रवणं कर्तव्यम्। तदर्थं वेदांत श्रवणे श्रोतव्यः इति नियमविधिः। विवरणैकदेशी मते परोक्ष ज्ञान फलकं वेदान्तानां श्रवणं ज्ञात्वा परोक्ष ज्ञानार्थत्वेनैव वेदांत श्रवणं कर्तव्यम्। तदर्थं वेदांत श्रवणे श्रोतव्यः इति नियमविधिः। अपरोक्ष ज्ञान फलके श्रुत वेदान्तानां मनन निदिध्यासने ज्ञात्वा तदर्थं ते च कर्तव्ये इत्यपि ते वदन्ति। यस्माद्धि विवरणैकदेशिनां मते वेदांत श्रवणात् परोक्ष ज्ञानं, वेदांत वाक्यानां मनन निदिध्यासनाभ्याम् अपरोक्ष ज्ञानं। तस्मात् परोक्ष ज्ञान फलकत्वेन वेदांत श्रवणं कर्तव्यम्। अपरोक्ष ज्ञान फलकत्वेन वेदान्तानां मनन निदिध्यासने च कर्तव्ये। अस्तु, तर्हि श्रवणं किमर्थं कर्तव्यम् इति चेत् तेषां मते परोक्ष ज्ञानार्थकं श्रवणं परोक्ष ज्ञानार्थत्वेन वेदांत श्रवणं कर्तव्यम् इति धिया श्रोतव्यः इति नियमविधिः इति। केषाञ्चित् अन्येषां वादिनां मते परोक्ष ज्ञानमेव वेदान्तानां फलम्। तस्मात् तत् ज्ञात्वा तदुद्देशेन परोक्ष ज्ञानोद्देशेन केवलं परोक्ष ज्ञानोद्देशेन वेदान्तानां श्रवणं कर्तव्यम्। अपरोक्ष ज्ञानं तर्हि कथं भवति इति चेत् संस्कृतेन मनसा भवति। पुनरपरेषां केषाञ्चित् वादिनां मते मनस्सहकारितया श्रवणम् अपरोक्ष ज्ञानजनकमस्ति। तथा ज्ञात्वा तदुद्देशेन मनस्सहकारितया अपरोक्ष ज्ञानार्थत्वेन वेदांत श्रवणस्य कर्तव्यता बोद्धव्या। तदर्थमेव वेदांत श्रवणे नियमविधिः। अथ प्रकृते संक्षेप शारीरकमते किम्? संक्षेप शारीरकमते तु पुरुष भ्रांति संस्कार निरास पूर्वकं वेदांत वाक्य तात्पर्य निर्णय फलकं श्रवणम् इति ज्ञात्वा तदुद्देशेन इत्युक्ते वेदांत वाक्य तात्पर्य निर्णयोद्देशेन श्रवणं कर्तव्यम्। वेदांत वाक्य तात्पर्य निर्णय फलकमस्ति श्रवणम् इति ज्ञात्वा तत्फलोद्देशेन श्रवणं कर्तव्यम्। श्रवणञ्च किम्? श्रवणमित्युक्ते न्यायविचार रूपमस्ति। मुमुक्षु पुरुषाणां भ्रांति संस्कारैः वेदांत वाक्य तात्पर्य निर्णयः प्रतिबद्धः अस्ति। अस्माकं मनसि स्थितैः बहुविधैः भ्रमरूप संस्कारैः खलु वेदांत वाक्य तात्पर्य निर्णयः प्रतिबद्धः वर्तते। तेषां प्रतिबन्धानां निरासाय एव न्यायविचारः क्रियते, श्रवणं क्रियते। श्रवणञ्च वेदांत वाक्य तात्पर्य निर्णयानुकूलः न्यायविचारः। तस्मिन् न्यायविचारे तदर्थं किमर्थं वेदांत वाक्य तात्पर्य निर्णयार्थं पुरुष भ्रांति संस्कार निरास पूर्वकं वेदांत वाक्यानां तात्पर्य निर्णयार्थं नियमविधिः। एवं नियमविधि पक्षे पंचमतानि उपन्यस्तानि। श्रवण विधि विचारे अपूर्व नियमविधि पक्षाणां सर्वेषामपि संग्रहः अत्र आहत्य षट् पक्षाः। अपूर्व विधि पक्षः एकः, नियम विधि पक्षाः पञ्च। अपूर्व विधि पक्षः प्रकटार्थकारस्य, नियम विधि पक्षाः पञ्च क्रमशः विवरणमतं, विवरणैकदेशिमतं, श्रवणं केवलं परोक्ष ज्ञानार्थकम् इति वादिनां मतं, मनस्सहकारितया श्रवणम् अपरोक्ष ज्ञानार्थकम् इति वादिनां मतं, संक्षेप शारीरकानुसारिणां मतं च। अपूर्व विधि पक्षं नियम विधि पक्षाश्च सर्वान् आहत्य एवं षट् पक्षाः।